अंगं हृदेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गता गतानि मालादृशोर्मधुकरीव महोत्पलेय सा मे श्रियं दिशतु सागरसम्भवायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकलिनिकपक्ष्मनेत्रम् भूत्ये भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितश्रुतकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितोरसिकैटभारेः धाराधरे स्फुरति यातडिदङ्गने वा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमातिनि मन्मथेन मय्यापते ततदिह मन्थरमीक्षणार्थम् मन्दालसञ्चमकरालयकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्द्रायाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रदृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टा पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः गीर्देवते ते गरुडध्वज सुन्दरीते शाकम्बरीते शशिशेखर वल्लभेते सृष्टिस्थिति प्रलय केलिषु संस्थितायै तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै रक्त्यै नमोऽस्तु रमणीय गुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्प
शक्त्यै नमोस्तु पुरुषोत्तम वल्लभाय नमोस्तु नालीकनिभाननाय नमोस्तु दुग्धोदधि जन्मभूम्यै नमोस्तु सोमामृतसोदराय नमोस्तु नारायणवल्लभाय नमोस्तु हेमाम्बुजपीठिकाय नमोस्तु भूमण्डलनायिकाय नमोस्तु देवादिदयावराय नमोस्तु शङ्खायुधवल्लभाय नमोस्तु देव्यै भृगुनन्दनाय नमोस्तु विष्णोरुरसिस्थिताय नमोस्तु लक्ष्म्यै कमलालयाय नमोस्तु दामोदरवल्लभाय नमोस्तु कान्त्यै कमलेक्षणाय नमोस्तु भूते भुवन प्रसूत्यै नमोस्तु देवादिभिरर्चिताय नमोस्तु नन्दात्मजवल्लभाय सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरणि शङ्कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननी अशेषलोकाधिनाथगृहिणी अमृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमूभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिक गुरुतरभाग्यभागिनः भवन्ति ते भुवि बुधभा